ऊर्ध्वे हयग्रीवमिष्टं ज्ञानं प्रदं परायणं विद्याविज्ञानदातारं नमामि भक्तवत्सलम्। एते पञ्चमुखा शक्त्या हनुमन्तं परं प्रभुम् एकदेशस्थितं नित्यं सर्वलोकैकपावनम् सर्वग्रहप्रशमनं सर्वदुष्टविनाशनम् ओ भूतप्रेतादिसंहारं नमामि भगवान्मुखम्। यः स्मरेत् पञ्चवक्त्रं तं ऊर्ध्वे हयग्रीवमिष्टं ज्ञानं प्रदं परायणं विद्याविज्ञानदातारं नमामि भक्तवत्सलम्। एते पञ्चमुखा शक्त्या हनुमन्तं परं प्रभुम् एकदेशस्थितं नित्यं सर्वलोकैकपावनम् सर्वग्रहप्रशमनं सर्वदुष्टविनाशनम् ओ भूतप्रेतादिसंहारं नमामि भगवान्मुखम्। यः स्मरेत् पञ्चवक्त्रं